देहि सौभाग्यमारोग्यम देहि मे परमं सुखम रूपम देहि जयम देहि यशो देहि दुसो जहि अस्मिन् गणे संलग्नाः अस्माकं छात्राः पठनोत्सुकाः अस्माकं छात्राः यथा भवन्तः जानन्ति यत् गतदिवसे कर्तृकर्मणोः कृति इति सूत्रस्य व्याख्यानं प्रचलितमासीत्, किन्तु सम्पूर्णस्य सूत्रस्य व्याख्यानं गतदिवसे नैव जातम्। अतः अस्य सूत्रस्य व्याख्यानप्रसङ्गे यः भागः अवशिष्टः तं भागम् आदाय अद्य विषयम् उपस्थापयामि। भवन्तः जानन्तु यत् कर्तृकर्मणोः कृति इत्यस्मिन् सूत्रे कृतिग्रहणस्य किं प्रयोजनम् इति विषयकं व्याख्यानं प्रचलति। अद्य कृतिग्रहणस्य किं प्रयोजनं भवितुमर्हति इति विषयमादाय एव स्वकीयं व्याख्यानम् उपस्थापयामि। तत्र कृतिग्रहणम् इति किं सिद्धान्तकौमुदीकारेण दत्तं तद्धिते माभूत् कृतपूर्वी कटं। तो पूर्वं कृतपूर्वी इति शब्दस्य सिद्धिः कथं जायते, व्याकरणदृष्ट्या व्याकरणशास्त्रदृष्ट्या कृतपूर्वी इति शब्दस्य कथं निर्वचनं भवति, साधुत्वं कया रीत्या भवति इति ज्ञानम् आवश्यकम् इति मत्वा पूर्वं कृतपूर्वी शब्दस्य साधुत्वनिर्वचनं क्रियते। यथा भवन्तः जानन्ति यत् क्री धातुः सकर्मकः विद्यते। सकर्मकेभ्यः धातुभ्यः कर्मणि प्रत्ययाः भवन्ति, किन्तु अस्माकं व्याकरणशास्त्रे अकर्मकविषये अस्ति काचित् व्यवस्था। सा च व्यवस्था इयं वर्तते यद् धातोः सकर्मकः यः धातुः सः तस्य धातोः अपि यदा कर्मत्वं न विवक्ष्यते सः धातुः अपि अकर्मकः भवति। एकस्मिन् श्लोके पद्ये एकस्यां कारिकायाम् उक्तं धातोः अर्थान्तरे वृत्ते धात्वर्थेनोपसंग्रहात्। धातोः अर्थान्तरे वृत्ते धात्वर्थेनोपसंग्रहात् प्रसिद्ध विवक्षातः इति एवं भूता कारिका विद्यते। अर्थात धातोः अर्थान्तरे वृत्ते एकः एव धातुः कस्मिंश्चित् अर्थे सकर्मकः भवति, सः एव धातुः अपरस्मिन् अर्थे भिन्न अर्थे अकर्मकः भवति धातोः अर्थान्तरे। यथा वह धातुः विद्यते, वह धातुः यदा गतिरूपे अर्थे विद्यते तदा वह धातुः सकर्मकः, अतएव लोके वाक्यप्रयोगः भवति यद् भारं वहति। किन्तु यदा वह धातुः गतिरूपे अर्थे नास्ति तदा नदी वहति इति वाक्यप्रयोगः भवति। नदी वहति इत्यत्र विचारयन्तु, सः एव वह धातुः अकर्मकः। एवमेव भूधातुः अकर्मकः, किन्तु यदा अनु इत्यादि उपसर्गाणां योजनं भवति भूधातुना सह, अनु इत्यादि उपसर्गाणां भूधातुना सह सम्बन्धः भवति, तदा सः एव अकर्मकः भूधातुः सकर्मकः भवति। अतएव सुखम् अनुभवति इत्यादि वाक्यप्रयोगाः भवन्ति। तो धातोः अर्थान्तरे वृत्ते धात्वर्थेनोपसंग्रहात् कस्यचित् धातोः यत् कर्म विद्यते तच्च कर्म यदि धात्वर्थ कुक्षि प्रविष्टः भवति सः अपि धातुः अकर्मकत्वेन व्यवहृतो भवति। यथा एकं सूत्रमस्ति शब्दवैर कलह कण्डमेघेभ्यः। अनेन सूत्रेण यङ् प्रत्ययः विधीयते, क्यङ् प्रत्ययः विधीयते। शब्द वैर कलह कण्व मेघेभ्यः अनेन सूत्रेण क्यङ् प्रत्ययः विधीयते। यथा शब्दं करोतीति शब्दायते।
तो शब्दम करोति इत्यस्मिन् विग्रहे क्यंग प्रत्यय कृते सति शब्दाय इति धातुः भवति। शब्दाय इति धातोः यत् कर्म शब्द रूपात्मकं कर्म तच्च शब्द रूपात्मकं कर्म धात्वर्थेनोपसंग्रहात् धात्वर्थ कुक्षि प्रविष्टत्वात् अयं धातुः अकर्मकः भवति अतएव शब्दायते इति भवति। तो धातोः अर्थान्तरे वृत्ते धात्वर्थेनोपसंग्रहात् अथ च यः धातुः सकर्मकत्वेन व्यवहृतः सः अपि धातुः यदि कर्मणः तस्य धातोः यदि कर्मत्वं न विवक्ष्यते सोऽपि धातु सः अपि धातुः अकर्मकः भवति। यथा गम धातुः सकर्मकः प्रसिद्धः अस्ति। यद् गम धातुः सकर्मकः ग्रामं गच्छति इत्यादि प्रयोगाः वाक्यप्रयोगाः भवन्ति, किन्तु तेन गतम् इत्यपि प्रयोगः भवति। तेन गतम् इत्यपि वाक्यप्रयोगः भवति। एवमेव देवदत्तेन गतम् इति वाक्यप्रयोगः भवति। तो भवन्तः विचारयन्तु, चिन्तयन्तु, यद् गम धातुः अस्ति सकर्मकः, अस्ति सकर्मकत्वेन प्रसिद्धः गम धातुः, किन्तु यदा कर्मणः प्रयोगः न क्रियते, कर्मवाचकस्य शब्दस्य वाक्ये उच्चारणं न क्रियते, कर्मणः अविवक्षा क्रियते, तदा गम धातुः अपि अकर्मको भवति। अतः भावे अक्ता प्रत्यय कृते सति तेन गतम् इत्यादि प्रयोगाणां इत्यादि वाक्यानां साधुत्वं जायते। एवं रीत्या क्री धातुः अपि सकर्मकः। तो क्री धातोः सकर्मकत्वेपि यदा कर्मणः विवक्षा न क्रियते तदा क्री धातुः अकर्मकः। एवंच कर्मणः अविवक्षा दशायां क्री धातोः अक्ता प्रत्यय कृते सति कृतमिति प्रयोगः भवति। कृतमिति सुबन्तस्य पूर्व इति सुबन्तेन सह सुप सुपः इत्यनेन सूत्रेण समासः। तो कृतः पूर्वं कृतं पूर्वं अनेन इति कृतपूर्वः। कृतपूर्व इति शब्दात् सपूर्वाच्च इत्यनेन सूत्रेण कर्तरि रूपे अर्थे इनि प्रत्यय कृते सति कृतपूर्वी इति वाक्यस्य कृतपूर्वी इति शब्दस्य साधुत्वं जायते। पुनश्च पूर्वकालिकी क्रिया कृतपूर्वी इत्यस्य कः अर्थः भवति? पूर्वकालिक क्रियाश्रयः। तो पूर्वकालिक क्रियाश्रयः कः? यदा कर्मत्वेन विवक्षा, यदा कर्मत्वस्य जिज्ञासा भवति तदा कर्मत्वेन तत्र कटस्य अन्वयः जायते। अतः कृतपूर्वी कटमिति वाक्यप्रयोगः। कट शब्दस्य वाक्यप्रयोगस्तु कृतः, किन्तु कृतपूर्वी इति शब्द साधुत्वे कट शब्दस्य न काचित् उपयोगिता, कट शब्दस्य न काचित् भूमिका विद्यते। अतः पूर्वं कृतपूर्वी शब्दस्य साधुत्वम् उपपादनीयम्। कृतपूर्वी शब्दस्य साधुत्व उपपादनानन्तरं यदा कर्मणः जिज्ञासा भवति तदा तां जिज्ञासां शान्तये तस्याः जिज्ञासायाः शान्तये तां जिज्ञासां तस्याः जिज्ञासायाः उपशमनाय कटपदार्थस्य सम्बन्धः भवति। इयमस्ति व्यवस्था, इयमस्ति सरणिः कृतपूर्वी शब्दस्य साधुत्व निर्वचनस्य। इदानीं कर्तृकर्मणोः कृति इत्यस्मिन् सूत्रे कृतिग्रहणाभावे कृतपूर्वी कटम् इत्यत्र कथम् आपत्तिः अस्ति, तस्याः आपत्तेः वारणं कथं भवति इति विषयम् इदानीम् उपस्थापयामि। तत्र
यदि सूत्रे कृतिग्रहणं न स्यात् तदा कृतपूर्वी कटम इत्यत्र कट शब्दात् अपि षष्ठी विभक्ति स्यात्। कथम? अत्र हि कृत इत्यत्र क्रीधात्वर्थ क्रियानिरूपितं कर्मत्वं कटे विद्यते। तो यदि क्रीधात्वर्थ क्रियानिरूपितं कर्मत्वम आदाय कट शब्दात् षष्ठी विभक्ति क्रियते तदा कृत ग्रहणेपि कट शब्दे षष्ठी संपन्ने कृत ग्रहणस्य सूत्रे वैयर्थ्यापत्तिः। तद वैयर्थ्यापत्तिभिः कल्पते यद कृदंत सहयोगेन यस्य उपस्थितिः कृदंत सहयोगेन यस्य उपस्थितिः तदकृत प्रत्यय या प्रकृति तादृश प्रकृति उपस्थाप्य या क्रिया तादृश क्रिया निरूपितं यद कर्मत्वं कर्तृत्वं च तस्मिन् कर्तरि कर्मणि षष्ठी विभक्ति भवति। अर्थात एतेन किम आयाति यद कृदंत पर्याप्त शक्ति उपस्थापित विषया या क्रिया कृदंत शक्ति उपस्थाप्य या क्रिया तया क्रिया निरूपितं तत् क्रिया निरूपितं यद कर्तृत्वं यच्च कर्मत्वं तस्मिन् कर्तरि कर्मणि षष्ठी भवति। यत्र तद्धितांत शक्त्या उपस्थाप्य या क्रिया तद्धितांत शक्त्या उपस्थाप्य या क्रिया या तद्धित प्रत्यय सहयोगेन उपस्थापिता या क्रिया तद क्रिया निरूपितं यद कर्मत्वं कर्तृत्वं च तस्मिन् कर्तरि कर्मणि षष्ठी न भवति। विचारयन्तु देवदत्तस्य ओदनस्य पाचकः। तो ओदनस्य पाचकः इत्यत्र पच धातोः णबुल प्रत्यय कृते सति पाचकः इति शब्दः निष्पद्यते। तत्र पाचकः इत्यत्र कृदंत सहयोगेन उपस्थापिता या क्रिया उत्पत्ति अनुकूलो पाचकः इति उत्पत्ति अनुकूलो व्यापार रूपात्मिका क्रिया तादृश व्यापारजन्यं यद फलं विक्लिति रूपं फलं तस्याः विक्लतेः आश्रयः ओदन विद्यते। अतः अत्र कर्तृकर्मणोः कृति इत्यनेन सूत्रेण षष्ठी विभक्ति भवति। ओदनस्य पाचकः इति प्रयोगः वाक्यप्रयोगश्च साधुतां भजति। कृतपूर्वी इत्यनेन किं भवति? कृतपूर्वी इति शब्दस्य अर्थः पूर्वकालिक क्रियाश्रयः। तत्र कृत शब्दः अपि विद्यते पूर्व शब्दः अपि विद्यते